अथ सप्तविंशोऽध्यायः। मिथुनराशेः आर्द्रानक्षत्रस्य चतुर्थचरणम्। शिव उवाच अथातः सम्प्रवक्ष्यामि चतुर्थचरणं शिवे कृतं नरेण यद्देवी पूर्वजन्मनि किल्बिषम्। अवन्तीपुरतो वात्सीत् शूद्र एको महाधनः कृषिकर्मरतश्चैव क्रयविक्रय तत्परः। व्यापारे सर्ववस्तूनि छागमेष पशूनि च सततं भक्ष्यते देवी छागमांसं विशेषतः। विक्रयः क्रियते छागं मेषयो गृहवासिनोः गजमश्वं तथा रत्नं वस्त्राणि विविधानि च। एकदा सूर्यग्रहणं दृष्टं तेन वरानने गोसहस्रं कृतं दानं भार्यया सहितेन वै। नर्मदायां विशालाक्षी स्वर्णवस्त्रयुतं तथा सुखं च बहुधा कृत्वा मृत्युलोके समुद्भवम्। स्वर्णकारस्य वै द्रव्यं व्यवहारनिमित्तकं गृहीतं चैव नो दत्तं ततः शृणु वरानने। ततो बहुगते काले शूद्रस्य मरणं ह्यभूत्। ततोऽसौ नरके घोरे वर्षलक्षद्वयं यथा तत्रैव बहुधा पीडां भुक्त्वा चैव सकर्मतः। पुनर्जातो मृत्युलोके काकश्च महिषो बकः। मानुषत्वं ततो देवी कुले महति वै शुभे स्वर्णकारस्य द्रव्यं वै गृहीतं पूर्वजन्मनि न दत्तं वै ऋणं देवी पुत्रस्य मरणं ततः। युवरूपो यदा जातो व्याधिग्रस्तस्तनुस्तदा देहार्धे वातरोगश्च पुत्रस्य मरणं ततः। भार्याद्वयसमायुक्तः एका प्रीतिमती भवेत् पूर्वजन्मनि यत्कर्म शुभाशुभशरीरतः। मृत्युलोकमनुष्येन भुज्यते नात्र संशयः। अथ ते सम्प्रवक्ष्यामि पापनिग्रहहेतवे गायत्री लक्षजाप्येन हरिवंशश्रवणेन च रथाश्ववस्त्रदानेन ग्रामदानेन वै तथा तिलधेनुप्रदानेन सर्वपापक्षयो भवेत्। स्वर्णमुद्रासहस्रस्य प्रतिमां कारयेत् बुधः पूर्वोक्तेन विधानेन पूजयित्वा प्रदापयेत्। पार्थिवं पूजयामास तथा गोमयनिर्मितं लक्षत्रयप्रमाणं च पञ्चगव्येन पूजयेत्। पञ्चामृतेन वा देवी गोदुग्धेनैव पूजयेत्। तथा च विविधैर्मन्त्रैः षडङ्गैर्वेदसम्भवैः अर्धाङ्गं मुच्यते रोगो नात्र कार्या विचारणा। वन्ध्यात्वप्रशमं याति लभेत् पुत्रं न संशयः मृतवत्सा लभेत् पुत्रं चिरञ्जीविनमुत्तमम्। इति सप्तविंशोऽध्यायः।